कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवते दशमस्कन्धे अथ चतुपञ्चाशत्तमोऽध्यायः। श्रीशुक उवाच इति सर्वे सुसंरब्धा वाहनारुह्यदंशिताः स्वे स्वेर्बले परिक्रान्ता अन्वीयुर्धतकार्मुकाः तानापतत आलोक्य यादवानीकयूथपाः तस्तु तत्सम्मुखा राजन् विस्फूर्य स्वधनुंसिते अश्वपृष्ठे गजस्कन्धे रथोपस्थे च कोविदाः मुमुचु शरवर्षाणि मेघा अदृश्वपो यथा प्रत्युर्बलं शरासारैर्छन्नं वीक्ष्य सुमध्यमा सव्रीडमेक्षत्तरवक्त्रं वयविह्वललोचना प्रहस्य भगवान्नाह मास्मुभैर्वामलोचने विनङ्क्षत्यधुनैवेतत् तावकैशात्रवं बलं तेषां तद्विक्रमं वीरा गदशङ्कर्षणादयः रमष्यमाणा नाराचैर्जग्नुर्हयगजान् रथान् पेतुशिरांसि रथिनाम् अश्विनां गजनां भुवि सकुण्डलकिरीटानि शोष्णिश्राणि च कोटिशः हस्तासासि गदेश्वासा करभा उर्वोङ्ग्रय अश्वास्वतरनागोष्ट्र खरमृत्युशिरांसि च हन्यमानवलानीका विष्णुविर्जयकाङ्क्षिभिः राजानो विमुखा जग्मुर्जरासन्दपुरःशराः शिशुपालं समभ्येत्य हृतदारमिवातुरं नष्टत्वशं गतोत्साहं शोष्यद्वदनमब्रुवन् भो वो पुरुषशार्दूल दौर्मनस्यमिदं त्यज न प्रिया प्रिययो राजन् निष्ठा देहिषु दृश्यते यथा दारुमयी योषिन् नृत्यते कुहकेक्षया एवमीश्वरतन्त्रोऽयम् ईहते सुखदुःखयो शौरैः सप्तदशाहं वै संयुगानि पराजितः त्रयोविंशतिभिः परं तथाप्यहं न शोचामि न प्रहस्यामि कर्हिचित् कालेन दैवयुक्तेन जानन् विद्रावितं जगत् अधुनापि वयं सर्वे वीरयूथपयूथपाः पराजिता फल्गुतन्त्रे यदुभिः कृष्णपालितैः रिपवो जिग्निरधुना काल आत्मानुसारिणी तदा वयं विजेष्यामो यदा कालप्रदक्षिणः एवं प्रबोधितो मैत्रैश्चैद्योगात् सानुगपुरं हतशेषा पुनस्तेऽपि ययुः स्वं स्वं पुरं नृपाः रुक्मी तु राक्षसोद्वाहं कृष्णविद् असहन् स्वसुः पृष्ठतोऽन्वगमत्कृष्णम् अक्षौहिण्यां व्रतो बली रुक्मिमर्षि सुसंरब्धः षण्वतां सर्वभूभुजां प्रतिजज्ञे महाबाहुर्दंशितः ससरासनः अहत्वा समरे कृष्णम् अप्रत्युय्य च रुक्मिणीं कुण्डिनं न प्रवेक्ष्यामि सत्यमेतद्ब्रवीमि वः इत्युक्त्वा रथमारुह्य सारथिं प्राह सत्वरः नोदयाश्वान्यथ कृष्णस्तस्य मे संयुगं भवेत् अद्याहं निशितैर्वाणैर्गोपालस्य सुदुर्मते नेष्ये वीर्यमदं येन स्वसा मे प्रसभं हृता विकथमान कुमतिर्ईश्वरस्या प्रमाणवित् रथैनैकेन गोविन्दं तिष्ठतिष्ठेत्यथा वयत् धनुर्विकृष्य सुदृढं जज्ञे कृष्णं त्रिभिशरैः आह चात्र क्षणं तिष्ठ यदूनां कुलपांशन कुत्र यासि स्वसारं मे मुषित्वाद्भाङ्क्षवद्धविः हरिष्येद्य मन्दं मन्द मायेन कूटयोधिनः यावन्न मे हतो वाणी शयीथा मुञ्चदारिकां स्मयन् कृष्णो धनुष्यत्वा षड्विर्विव्याधरुक्मिणम् अष्टविश्चतुरो वाहान् द्वाभ्यां सूतं ध्वजं त्रिभिः शौचान्यद्धनुरादाय कृष्णं विव्याधपञ्चभिः तैस्ताडितसरोहैस्तु चिच्छेदधनुरच्युतः पुनरन्यम् उपादत्त तदप्यच्छनदव्ययः परिहं पट्टशं शूलं चर्माशीशक्तितोमरौ यद्यदायुधमादत्त तत्सर्वं शोषयन्नद्धरिः तथोररादवप्लुत्य खड्गपाणिर्जिघांसया
कृष्णमभ्यद्रवत्क्रुद्धः पतंग इव पावकम् तस्य चापततः खड्गं तिलशश्चर्म चेषुभिः छित्त्वा समाददे तिग्मं रुक्मिणं हन्तुमुद्यतः दृष्ट्वा भातृवधो योगं रुक्मिणी भयविह्वला गतित्वा पादयोर्भर्तुर्उवाच करुणं सती योगेश्वरा प्रमेयात्मन् देवदेव जगत्पते हन्तुं नार्हसि कल्याण भ्रातरं मे महाभुज। श्रीशुक उवाच तया परित्राशविकम्पिताङ्गया शुचावशुष्यन्मुखरुद्धकण्ठया कातर्यविशंसितहेममालया गृहीतपादकरुणोऽन्यवर्तत चैलेन बद्ध्वा तमसाधुकारिणं समश्मकेशं प्रवपन् व्यरूपयत् तावन्ममर्दूपरसैन्यमद्भुतं यदुप्रवीरा नलिनीं यथा गजाः कृष्णान्तिकमुपव्रज्य ददर्शुस्तत्र रुक्मिणीं तथा भूतं हतप्रायं दृष्ट्वा सङ्कर्षणो विभुः विमुच्यबद्धं करुणो भगवान् कृष्णमब्रवीत् असादिध्वं त्वया कृष्ण कृतमस्म जुगुप्सितं वपनम् अश्रुकेशानां वैरूप्यं सुहृदो वदः मैवास्मान् साद्वसूयेथा भ्रातृवैरूप्यचिन्तया सुखदुःखदो न चान्योऽस्ति यतः स्वकृतभुक्पुमान् बन्धुर्वधार्हदोषोऽपि न बन्धोर्वदमर्हति त्याज्य स्वेनैव दोषेण हतः किं हन्यते पुनः क्षत्रियाणामयं धर्मः प्रजापतिविनिर्मितः भ्रातापि भ्रातरं हन्यात् येन घोरतरस्ततः राजस्य भूमेर्वित्तस्य श्रियो मानस्य तेजसः मानिनोऽन्यस्य वा हेतु श्रीमदान्दाक्षपन्तिः तवेयं विषमा बुद्धिः सर्वभूतेषु दुर्हृदां यन्मन्यसे सदा भद्रं सुहृदां भद्रमज्ञवत् आत्ममोहो नृणामेष कल्प्यते देवमायया सुहृद् उदासीन इति देहात्ममानिनाम् एक एव परो यात्मा सर्वेषामपि देहिनां नानेव गृह्यते मूढैर्यथा ज्योतिर्यथा नवः देह आद्यन्तवानेश द्रव्यप्राणगुणात्मकः आत्मन्यविद्यया क्लप्तः संसारयति देहिनं नात्मनोऽन्येन संयोगो वियोगश्चासतः सति तद्धेतुत्वात् तत्प्रसिद्धिर्दृग्रूपाभ्यां यथा रवेः जन्मादयस्तु देहस्य विक्रियानात्मनः क्वचित् कलानामिव नैवेदो मृतिर्हस्य कहुरिव यथा शयान आत्मानं विषयान् फलमेव च अनुभुङ्क्तेऽप्यसत्यर्थे तथाप्नोत्यबुधो भवम् तस्मादज्ञानजं शोकम् आत्मशोषविमोहनं तत्त्वज्ञानेन निर्हृत्य स्वस्था भव शुचिस्मिते। श्रीशुक उवाच एवं भगवता तन्वी रामेण प्रतिबोधिता वैमनस्य परित्यज्य मनोबुद्ध्या समादधे प्राणावशेष उत्सृष्टो द्विद्भिर्हतबलप्रभः स्मरन् विरूपकरणं विथतात्ममनोरथः चक्रे भोजकटं नाम निवासाय महत्पुरम् अहत्वा दुर्मतिं कृष्णम् अप्रत्यूय यवीयसीं कुण्डिनं न प्रवेक्ष्यामि इत्युक्त्वा तत्रावशदृशा भगवान् भीष्मकसुताम् एवं निर्जित्य भूमिपान् पुरमानीय विधिवत् उपये मे कुरुद्वः तदा महोत्सवो नृणां यदुपर्यां गृहे गृहे अभूदनन्यभावानां कृष्णे यदुपतौ नृप नरा नार्यस्य मुदिता प्रमष्टमणिकुण्डलाः पारिवर्हुम् उपाजन्नुर्वरयो चित्रवाससोः सा वृष्णिपुर्युत्तभितेन्द्रकेतुभिर्विचित्रमाल्याम्बररत्नतोरणैः बभौ प्रतिद्वार्युपक्लप्तमङ्गलैः आपूर्णकुम्भा गुरुधूपदीपकैः सिक्तमार्गामदश्युद्भिराहूतप्रेष्ठभूभुजां गजैर्द्वाषु परामृष्टं रम्भापु गोपशोभिता कुरु सञ्जय कैकेय्य विदर्भ यदुकुन्तयः मिथो मुमुदिरे तस्मिन् सम्भ्रमात् परिधावतां रुक्मिण्याः हरणं श्रुत्वा गीयमानं ततस्ततः
राजानो राजकन्याश्च बभूवुर्भृशविस्मिताः द्वारकायामभूद्राजन् महामोदपुरौकशां रुक्मिण्या रमयोपेतं दृष्ट्वा कृष्णं श्रियपतिं। जय जय स्वस्ति। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे रुक्मिणी उद्वाहे चतुपञ्चाशत्तमोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो नमः।